अर्घ्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे शुद्ध आचमनीयं समर्पयामि। स्नपयामि। आपोष्टाङ्गयोहदानभूर्जेतदातः महेरणाय चक्षसे योगस्वतमोरसस्तस्य भागे देहनः कुशलेरव मातरः तस्मादङ्गवामुगो यस्य क्षया यत्पदः आपो जनेताजनः शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्धाचमनीयं समर्पयामि। रक्षाबन्धनाधिष्ठानदेवताभ्यो नमः। वस्त्रयुक्तं समर्पयामि। रक्षाबन्धनाधिष्ठानदेवताभ्यो नमः। उपवीतं समर्पयामि। रक्षाबन्धनदेवताभ्यो नमः। दिव्यश्रीचन्दनं समर्पयामि। आयुर्वेदपरायणे दुर्वारोहणपुष्पणीः कदाच मन्दरे समुद्रस्य गृहाय मे रक्षाबन्धनादेवताभ्यो नमः। अलङ्करणात् समाभरणात् पुष्पान् समर्पयामि। पुष्पैः पूजयामि। भवाय देवाय नमः। सर्वाय देवाय नमः। ईशानाय देवाय नमः। पशुपते देवाय नमः। रुद्राय देवाय नमः। रुद्राय देवाय नमः। भीमाय देवाय नमः। महतो देवाय नमः। धूपमाग्रापयामि। वनस्पतिर्भवेर्दिव्यैः नानागन्धैः आग्रे सर्वदेवानां धूपोऽयं प्रतिविशः। रक्षाबन्धनदेवताभ्यो नमः। धूपमाग्रापयामि। साक्षात् दीपं दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि।